श्रीरामानुस्मृतिस्तोत्रं ब्रह्मोवाच वन्दे रामं जगद्वन्द्यं सुन्दरास्यं शुचिस्मितं कन्दर्पकोटिलावण्यं कामितार्थप्रधायकं भास्वत्किरीटकटककटिसूत्रोपशोभितम् विशाललोचनं भ्राजत्तरुणारुणकुण्डलं श्रीवत्सकौ वनमालिनं। वनमालिनम् मुक्ताहारसुशोभाड्यमुद्रिकारत्नभासुरम् सर्वाङ्गसुन्दरं हृद्यं द्विभुजं रघुनन्दनं नीलजीमूतसङ्काशम् नीलालकवृताननम् ज्ञानमुद्रालसद्वक्षो ज्ञानमयं हरिम् वामजानूपरिण्यस्ता वामहस्ताम्बुजं प्रभुं वीरासने समासीनं विद्युत्पुञ्जनिभाम्बरम् कोटिसूर्यप्रतीकाशं कोमलाङ्गसमुज्ज्वलम् जानकीलक्ष्मणाभ्यां च वामदक्षिणशोभितम् हनुमद्रविमुख्यादिकपिमुख्यैश्च सेवितम् दिव्यरत्नसमायुक्तसिंहासनगतम् प्रभुम् प्रत्यहम् प्रातरुत्थाय द्यात्वैवं राघवम् हृदि एभिः षोडशभिर्नामपद्यैस्तुत्वा स्तुत्वा नमोद्धरीं नमो रामाय शुद्धाय बुद्धाय परमात्मने विशुद्धज्ञानदेहाय रघुनाथाय ते नमः नमो रावणहन्त्रे ते नमो वालीविनाशिने नमो वैकुण्ठनाथाय नमो विष्णुस्वरूपिणे नमो यज्ञस्वरूपाय यज्ञभोक्त्रे नमो नमः योगिध्येयाय योगाय परमानन्दरूपिणे शङ्करप्रियमित्राय जानकी जानये नमः य एवं प्रातरुत्थाय भक्तिश्रद्धा समन्विता षोडशैतानि नामानि रामचन्द्रस्य नित्यशः पठेद्विद्वान् स्मरन् रामं स एव स्याद्रगोत्तमः श्रीरामे भक्तिरचला भवत्येवा हि सर्वदा समये समनुप्राप्ते राघवः सीतया सह हृदि सन्दृश्यते तस्य साक्षात् सौमित्रिणा सह नित्यं चापररात्रेषु रामस्यैतां समाहितः उच्यतेऽनुस्मृतिं जप्त्वा मृत्युदारिद्र्यपातकैः इति ब्रह्म प्रोक्त श्रीरामानुस्मृतिस्तोत्रम्